नियतिकृतनियमरहितां लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। अद्य काव्यप्रकाशस्य दशमोल्लासे अलंकारद्वयं प्रतिपादनीयं वर्तते। तत्र प्रथमः अलंकारः वर्तते सूक्ष्मनामकः, सूक्ष्मालंकारः। अपरः अलंकारः अस्ति सारालंकारः, यस्य अलंकारस्य नाम सार इति वर्तते। अतीते दिने उत्तरालंकारस्य विषये चर्चा कृता। अद्य एतत् अलंकारद्वयं विचारणीयम् अस्ति। तत्र प्रथमः यः सूक्ष्मालंकारः वर्तते, तस्य लक्षणं काव्यप्रकाशकारेण एवं कृतम्। कुतोऽपि लक्षितः सूक्ष्मः अप्यर्थः अन्यस्मै प्रकाश्यते धर्मेण केनचित् यत्र तत्सूक्ष्मं परिचक्षते। विद्वांसः तत् सूक्ष्मं सूक्ष्मनामकम् अलंकारं परिचक्षते वदन्ति। किं तत् तर्हि उच्यते यत् प्रकाश्यते। प्रकाशन क्रिया या वर्तते, प्रकाशनम नाम अत्र बोधनम ज्ञापनम। तत्प्रकाशनम एव सूक्ष्म शब्देन उच्यते। तर्हि कस्य प्रकाशनम? तर्हि अस्ति अर्थस्य प्रकाशनम। कस्य अर्थस्य प्रकाशनम? तो सूक्ष्मस्य अर्थस्य प्रकाशनम। यत्र कश्चित् वक्ता वक्त्री वा सूक्ष्मस्य अर्थस्य प्रकाशनं करोति। सूक्ष्मम् अर्थम् अन्यान् प्रति बोधयति। तत्सूक्ष्मम् उच्यते। प्रकाशनस्य ज्ञापनस्य सूक्ष्म विषयत्वात् तत्प्रकाशनम् एव सूक्ष्मम् उच्यते। कः अर्थः सूक्ष्मः? अत्र सूक्ष्म शब्देन विवक्षितः वर्तते अर्थः तीक्ष्णमति संवेद्यः। यः अर्थः सर्वैः ज्ञातुं न शक्यते। येषां मतिः बुद्धिः तीक्ष्णा भवति, ये प्रतिभाशालिनः भवन्ति। तो प्रतिभा या वर्तते, अति सूक्ष्मा या बुद्धिः वर्तते, तया एव बुद्ध्या यह अर्थः
सम्यक रूपेण वेद्यः संवेद्यः ज्ञेयः भवति। तीक्ष्ण बुद्धेः विषयः यः अर्थः सोऽर्थः अत्र सूक्ष्म उक्तः। एवं यस्मिन् अर्थे तीक्ष्ण बुद्धि विषयता भवति सोऽर्थः सूक्ष्मः। तो सूक्ष्मः तीक्ष्णमति संवेद्यः अर्थः यत्र प्रकाश्यते बोध्यते। कस्मै बोध्यते तर्हि उच्यते अन्यस्मै बोध्यते। अन्यं प्रति प्रकाश्यते। कश्चित् वक्ता अति सूक्ष्मं तीक्ष्ण बुद्धि बोध्यम अर्थम ज्ञात्वा तम अर्थम अन्यस्मै प्रकाशयति। स सूक्ष्मः अर्थः यः वर्तते तस्य प्रकाशनम बोधनम ज्ञानम विना न संभवति। योऽर्थः पूर्वं न ज्ञातः भवति सोऽर्थः शब्देन प्रकाशयितुं न शक्यते। कश्चिदपि वक्ता पूर्वं केनचित् प्रमाणेन अर्थं जानाति तदनन्तरं अर्थं ज्ञात्वा तम अर्थम अन्यस्मै प्रकाशयति। सूक्ष्मः यः अर्थः योऽर्थः वक्त्रा अन्यस्मै प्रकाश्यते सोऽर्थः पूर्वं लक्षितः भवति वक्त्रा ज्ञातः भवति। तर्हि केन ज्ञातः अत्र अर्थः विवक्षितः? ज्ञानस्य साधनं किम् अस्ति? तर्हि उच्यते कुतः यपि कस्मादपि प्रमाणात् ज्ञातः यस्मात् कस्मादपि प्रमाणात् लक्षितः। सूक्ष्मः यः अर्थः सोऽर्थः केनचित् वक्त्रा यत्र अन्यस्मै अन्यं प्रति बोधनाय प्रकाश्यते शब्देन ज्ञाप्यते तत् सूक्ष्मार्थस्य प्रकाशनम सूक्ष्मालंकारः उच्यते। एवं सूक्ष्मस्य अर्थस्य यत् ज्ञानं वक्तरि भवति तस्य ज्ञानस्य साधनं किंचिदपि भवितुम् अर्हति। अत्र कारिकायां कुतः यपि इति प्रयुक्तम्। तर्हि केनचित् प्रमाणेन तीक्ष्णमति वेद्यः अर्थः पूर्वं ज्ञातः तदनन्तरं तस्य अर्थस्य वक्त्रा शब्देन प्रकाशनं भवति। तत्र प्रकाशकं यत् वाक्यं प्रकाशकः यः शब्दः भवति तेन शब्देन तस्य सूक्ष्मस्य अर्थस्य प्रकाशनं कथं भवति? तर्हि उच्यते केनचित् धर्मेण।
केनचित् धर्मेण प्रकाशनम्। एवं कारिकायाः वाक्यार्थः भवति यत्र यस्मिन् अलङ्कारे केनचित् प्रमाणेन ज्ञातस्य तीक्ष्ण बुद्धि संवेद्यस्य अर्थस्य अन्यं प्रति केनचित् धर्मेण यत् प्रकाशनं तत् प्रकाशनं सूक्ष्मम् उच्यते। सूक्ष्मं परिचक्षते विद्वांसः। कारिकायां कुतः अपि इति उक्तम् अस्ति। तो कुतोपि इति वर्तते। तत्र कुतः इति पदस्य अर्थं वृत्तिकारः वदति आकारात् इंगितात् वा। सूक्ष्मः अर्थः आकारात् ज्ञातः भवति अथवा इंगितात्। आकारः वर्तते कस्यचित् मुखादिरूपस्य आकारस्य रूपादेः अन्यथात्वम्। यथा मुखे कदाचित् मालिन्यम् आगच्छति तो मलिनः आकारः। तो मलिनेन आकारेण ज्ञायते यत् यस्य आकारः मुखाकारः मलिनः तस्मिन् पुरुषे तदात्मनि शोकः वर्तते, दुःखं वर्तते। प्रसन्नः यदि आकारः तदा प्रसन्नेन आकारेण तस्मिन् पुरुषे हर्षः लक्षितः भवति। तो आकारः वस्तुतः संस्थान विशेषः वर्तते। अवयवानां संयोग विशेषः आकारः। इंगितं भवति चेष्टा। चेष्टा शरीरे भवति, अतएव चेष्टाश्रयः शरीरम् उच्यते। तर्हि कश्चित् पुरुषः यदि कांचित् प्रति कटाक्षं करोति, वक्रेण नेत्रेण पश्यति, तो वक्रनेत्रेण कटाक्षेण दर्शनम् ऐसा चेष्टा वर्तते। यत्न पूर्विका ऐसा वर्तते चेष्टा। अतः शारीर चेष्टा जा वर्तते, शारीरी शरीर संभवा जा चेष्टा, तत् इंगितम् अत्र कथितम्। एवं कश्चित् वक्ता पूर्वं कस्यचित् पुरुषस्य आकारं पश्यति अथवा तस्य चेष्टां पश्यति। तदनन्तरं तस्मिन् पुरुषे वर्तमानः तत्पुरुष संबद्धः यः कश्चन अर्थः, यह अर्थः सर्वैः वेत्तुं न शक्यते, सोऽर्थः तेन वक्त्रा ज्ञायते। तदनन्तरं स एव अर्थः केनचित् धर्मेण अन्यान् प्रति प्रकाश्यते। एतादृशं प्रकाशनं यत्र भवति यस्मिन् अलङ्कारे सोऽलङ्कारः
सूक्ष्मं सूक्ष्मः उच्यते, सूक्ष्मालंकारः अयम् अस्ति, तम अलंकारं सूक्ष्मं कथयन्ति। एतत् उदाहरणेन वस्तुतः स्पष्टं भवति। वृत्तौ लिखितं कुतोपि आकारात् इंगितात् वा। सूक्ष्मः कः अर्थः? तो तीक्ष्णमति संवेद्यः। तीक्ष्णा सूक्ष्मा यस्याः बुद्धिः भवति, यस्याः बुद्धिः सूक्ष्मं सर्वैः अवेद्यम् अपि अर्थं या बुद्धिः जानाति, सा तीक्ष्णमतिः, तीक्ष्णबुद्धिः वर्तते। तो तीक्ष्णया मत्या संवेद्यः अर्थः सूक्ष्मः। उदाहरणं दीयते। वक्त्रस्यन्दी स्वेदबिन्दुप्रबन्धैः दृष्ट्वा भिन्नं कुमकुमं कापि कंठे पुंस्त्वं तन्व्या व्यञ्जयन्ती वयस्या स्मित्वा पाणौ खड्गलेखां लिलेख। अत्र वर्णितं वर्तते यत् काचित् वयस्या, काचित् सखी अस्ति नायिकायाः, सा सखी नायिकायाः कंठे कुमकुमं पश्यति। नायिकया पूर्वं कंठे कुमकुमस्य लेपः कृतः, किन्तु कालांतरे दृष्टं यत्, अथवा अपरस्मिन् दिने दृष्टं यत् कुमकुमस्य यः आकारः, कुमकुम द्रवस्य अवयवानां यः सन्निवेश विशेषः वर्तते, स भिन्नः अस्ति। कंठे कुमकुमावयवानां यः संयोगः, स भिन्नः। कुमकुमं मन्ये प्रोक्षितं प्रोञ्छितं। कथं? तो नायिकायाः मुखात् स्वेदबिन्दवः पतन्ति स्म, एवं स्वेदजलस्य धारा प्रवहति। तो स्वेदजलस्य धारया नायिकायाः कंठे विद्यमानं यत् कुमकुमं तत् भिन्नं भवति, विरलं भवति, प्रोञ्छितं भवति। कुमकुमस्य भिन्नतां दृष्ट्वा, कुमकुमस्य यः पूर्वः आकारः आसीत्, स आकारः इदानीं स्वेदबिन्दुप्रबन्धैः भिन्नः। तेन आकारेण नायिका अनुमानं करोति यत् एषा, तेन वयस्या या वर्तते सखी, सा अनुमानं करोति यत् एषा या नायिका वर्तते, सा विपरीतरतिं कृतवती। विपरीतरतौ पुरुषः एव पर्यङ्के अधः शयानः भवति। सर्वं सुरतव्यापारं पुरुषोपरि स्थिता नायिका एव संपादयति। तो नायिका एव सर्वं व्यापारं कृतवती, तश्रमः जातः। तेन श्रमेण मुखात्
से स्वेद बिंदु धारा प्रवाहिता जाता तेन कुंकुमस्य आकारः भिन्नः। सा नायिका सखीनां मध्ये यदा आगता तस्याः कुंकुमाकारः भिन्नः स्वेदबिंदु प्रबंधैः। तस्सा चतुरा तीक्ष्णमतिः या वर्तते सखी सा ज्ञातवती यत अनया पुरुषायितं पुरुषवद आचरितं सुरतक्रीडायां। यतो हि यदि इयं नायिका अधः भवेत् शय्यायां नायकः एव उपरि स्यात् तर्हि नायिकायाः मुखात् या स्वेद जलधारा पतिता सा तु शय्यायामेव पतिता भवेत्। कंठे स्वेद जलधारायाः संपर्कः न भवेत्। कंठे स्वेद जलधारायाः संबंधः तदैव संभवति यदा नायिका एव उपरि स्थिता सर्वं व्यापारं संपादयति। अतः कंठे स्वेद बिंदु प्रबंधानां संपर्कः अभवत्। अतः स्वेद बिंदु प्रबंधैः कंठे कुंकुमं भिन्नं दृष्ट्वा कुंकुमाकारस्य भेदेन अत्र पुरुषायितं विपरीतरतिः या वर्तते तो विपरीतरति रूपः जः अर्थः वर्तते सवयस्यया अनुमितः। तो विपरीतरतिः अनुमिता आकारात् कुंकुमस्य भिन्नाकारात् विपरीतरतिः नायिकया कृता अनुमिता। तां विपरीतरतिं सा सखी अन्याः सखीः प्रति अपि बोधयितुम् इच्छति। तर्हि सा सखी वयस्या किं कृतवती? नायिकायाः हस्ते खड्गस्य चित्रं लिखितवती। खड्गस्य लेखां सा सखी लिलेख। कुंकुमादिभिः द्रव्यैः स्त्रियः कपोले हस्ते च विविधाः आकृतिः लिखन्ति लेखयन्ति च इति प्रसिद्धिः अस्ति। अतः सा वयस्या नायिकायाः करे खड्गलेखां लिलेख। तो खड्गलेखन रूपः जः यत्र वर्तते धर्मः तेन धर्मेण खड्गाकृति लेखनं क्रिया वर्तते। एवं क्रियारूपेण धर्मेण सा वयस्या अन्याः वयस्याः प्रति अन्याः सखी प्रति प्रकाशयति बोधयति यत अनया विपरीतरतिः कृता पुरुषव्यापारः कृतः पुरुषायितम् अनया। अतः एषा पुरुषभूता अस्ति पुरुषव्यापारवती अस्ति। तो पुरुषस्य हस्ते खड्गः शोभते। अतः खड्गलेखामेव सा लिखितवती। एतत् इदं वर्तते तात्पर्यम् अस्य पद्यस्य।
तो वक्त्रस्यन्दी स्वेद बिंदु प्रबंधै, वक्त्रात् मुखात् स्यन्दिनः स्यन्दनशीलाः प्रवहनशीलाः ये स्वेद बिंदवः सन्ति तेषां स्वेद बिंदूनां प्रबंधैः धाराभिः समूहैः नायिकायाः कंठे कुमकुमं भिन्नं दृष्ट्वा, कुमकुमं भिन्नाकारं दृष्ट्वा कापि या वयस्या वर्तते सा वयस्या पूर्वं स्मितं कृतवती, स्मित्वा मंदहास्यं कृतवती, यतो हि एषा बुद्धवती, एषा मामकीना नायिका सखी अद्य पुरुषरूपा वर्तते इति स्मित्वा, और तन्वीया वर्तते नायिका कृशांगी, तस्याः तन्व्याः कृशांग्याः नायिकायाः पुंस्त्वं व्यंजयन्ति, पुरुषत्वं प्रकाशयन्ति, पुरुषत्वं प्रकाशयन्ति। पाणौ तन्व्याः पाणौ हस्ते खड्गलेखां लिलेख, खड्गलेखां लिखितवती। एवं अत्र तन्व्या नायिकया कृताया विपरीत रतिः, तद विपरीत रति रूपः यः पदार्थः वर्तते सः तीक्ष्णमत्या एव ज्ञातुं शक्यते। तत्र तादृशस्य पदार्थस्य ज्ञाने कुमकुमस्य भिन्ना आकृतिः, स्वेदबिंदु प्रबंधैः भिन्ना कुमकुमस्य आकृतिः तत्र प्रमाणं भवति। पुनः स विपरीतरतिरूपः अर्थः व्यंजनया यत्र प्रकाशितः, खड्गलेखालेखनेन व्यंजनया प्रकाशितः कि सा पुमान् वर्तते, पुंस्त्वम् अस्याम् अस्ति पुंग व्यापारवत्वात्, खड्गलेखनं व्यंजकम् अस्ति नायिकायाः पुंस्त्वस्य विपरीतरतेः व्यंजिका वर्तते खड्ग लेखा। एवं अत्र वक्त्रस्यन्दी स्वेद बिंदु प्रबंध भिन्नेन कुमकुमेन लक्षितस्य पुरुषायितस्य विपरीतरति रूपस्य पदार्थस्य वयस्यया सख्या अन्याः सखीः प्रति पाणौ खड्ग रेखा लेखन रूपेण धर्मेण प्रकाशनम् अस्ति। भिन्नाकार कुमकुमेन लक्षितस्य सूक्ष्ममति वेद्यस्य विपरीतरति रूपस्य अर्थस्य अत्र खड्गलेखा लेखन रूपेण धर्मेण अन्याः प्रति कयाचित् सख्या प्रकाशनम यत् वर्तते तत्प्रकाशनम
अत्र सूक्ष्मालंकारः अस्ति तदेव उच्यते। अत्र आकृतिम अवलोक्य श्वेत बिंदु नायिका या बहिः निःसृतवती स्वप्रकोष्ठात् तस्याः मुखे स्वेद बिंदवः आसन्। स्वेद बिंदुभिः कुमकुमम् अपि भिन्नम् आसीत्। एवं भिन्न कुमकुम विशिष्टा स्वेद बिंदु विभूषिता नायिकायाः मुखाकृतिः इत्यपि वक्तुं शक्यते। तो ईदृशी या मुखाकृतिः तया स सूक्ष्मः अर्थः पुरुषायित रूपः अर्थः ज्ञातः। तो अत्र आकृतिम अवलोक्य कयापि वितर्कितं विचारितं अनुमितं पुरुषायितं यत् वर्तते पुरुषवदाचरितं यत् वर्तते विपरीतरतं यत् वर्तते तत् अश्लीलता लेखनेन अश्लीलतायाः खड्गस्य लेखनेन वैदग्ध्यात् चातुर्येण यत्र प्रकाशनं कृतं वयस्या या वर्तते सखी सा वस्तुतः चतुरा अतएव व्यंजनया एव गोपनीयं रहस्यं प्रकाशयति। अन्याः सखीः प्रति न तो साक्षात् वदति अनया पुरुषायितम् इति। तो अश्लीलतायाः लेखनेन वैदग्ध्यात् यभिव्यक्तिम् उपनीतम् यभिव्यञ्जितम् इत्यर्थः। पुंसामेव कृपाण प्राणिता भवति। कृपाण प्राणिता योग्या अस्ति पुंसामेव पुंभिः एव खड्ग धारणं योग्यं वर्तते। योग्यत्वात् एवं आकारेण लक्षितस्य पुरुषायित रूपस्य अर्थस्य अन्याः सखीः प्रति खड्गलेखालेखन धर्मेण यत् प्रकाशनं वर्तते तादृशं यत् सूक्ष्मम् अस्ति सूक्ष्मालंकारः यः वर्तते तादृशः सोत्र उदाहृतः। तो आकारेण लक्षितस्य पुनः इंगितेन लक्षितस्य अर्थस्य सूक्ष्मस्य अर्थस्य प्रकाशनं यत्र भवति तस्य उदाहरणम् अग्रिमं दीयते। संकेत कालमनशं बिटं ज्ञात्वा विदग्धया ईशन् नेत्रार्पिताकूतं लीला पद्मं निमीलितम्। अत्र कश्चन बिटः नायक विशेषः भवति यः धूर्तैः सह विचरति। संभोगे एव तस्य सर्वाः संपत्तयः नष्टाः भवन्ति। तो संभोग क्षीण संपत्तिः यः वर्तते धूर्तैः सह चरः यः भवति स बिटः उच्यते। स बिटः कस्याश्चित् नायिकायाः समीपं गच्छति। स संकेत कालं याचते कस्मिन् काले अहं रन्तुं त्वया आगच्छेयम् इति सूचयति। नायिकापि चेष्टया सूचयति यत् सायंकाले त्वया आगन्तव्यम्। इदं पद्यं तु प्रसिद्धं वर्तते साहित्य दर्पण ध्वन्यालोकादौ। प्रायेण सर्वत्र
उद्धृतम वर्तते। अतः अत्र अर्थः अस्ति विदग्धया काचित् विदग्धा चतुरा या वर्तते उपनायिका, अर्थात परकीया या नायिका या वर्तते, सा नायिका बिटम दृष्ट्वा बिटम ज्ञात्वा बिट नामकं नायकं बिट रूपं नायक विशेषम जारम ज्ञात्वा लीला पद्मं निमीलितम। सा विदग्धा नायिका स्वकरे क्रीडार्थम एकं पद्मं धारयति स्म। तत्पद्मं यत् वर्तते तत्पद्मं तया निमीलितम। तर्हि बिटम ज्ञात्वा, कीदृशं बिटम, तो संकेत काल मनसम। संकेत काले मनः वर्तते यस्य स संकेत काल मनाः तम संकेत काल मनसम। संकेत कालम ज्ञातुम यः इच्छति तम बिटम ज्ञात्वा अयम बिटः संकेत कालम जिज्ञासते इति ज्ञात्वा। तो अयम बिटः संकेत कालम ज्ञातुम इच्छति इति नायिकया कथं ज्ञातम्? तर्हि उच्यते कीदृशं बिटं त ईशन नेत्रार्पिता कूतम्। अन्यत्र पाठः वर्तते हसन नेत्रार्पिता कूतम्, किन्तु अत्र ईशन नेत्रार्पिता कूतम् ईशत नेत्रेण, अर्थात ईशत जत वर्तते नेत्रम, नेत्र प्रान्तः यः वर्तते, अर्थात यः कटाक्षः वर्तते, तेन ईशन नेत्रेण मने वक्रेण नेत्रेण अर्पितः मने बोधितः आकूतः संकेत काल विषयः स्वकीयः अभिप्रायः येन तम अभिप्राय सूचकः यः वर्तते व्यापार विशेषः सोपि अत्र आकूत शब्देन विवक्षितः अस्ति। अर्थात बिटः नायिकायाः समीपे गतवान्, स स्वनेत्रं स्वनयनम् ईशत् कृतवान्, संकुचितवान् अर्थात वक्रं कृतवान्, कटाक्षं कृतवान् नायिकां प्रति। तेन कटाक्षेन तस्य संकेत काल रूपः यः अभिप्रायः वर्तते स नायिकया अवगतः ज्ञातः। एवं ईशन नेत्र अर्थात नेत्र संकोचः यः वर्तते वक्रेण नेत्रेण दर्शनम अर्थात कटाक्षः यः वर्तते स वर्तते इंगितम, चेष्टा शारीर व्यापारः अस्ति। तेन व्यापारेण उपनायिका या वर्तते सा ज्ञातवती यत् अयं संकेत कालं ज्ञातुम् इच्छति। अन्यत्र वर्तते हसन नेत्रार्पिता कूतम, तो हसद्भ्याम
नेत्राभ्याम अर्थात विकसद्भ्याम नेत्राभ्याम हर्षेण सूचितः संकेत काले अभिप्रायः येन तं विटं ज्ञात्वा इत्यर्थः तत्पाठपक्षे कृतः वर्तते। एवं नायिका नायक कृत कटाक्ष रूपया चेष्टया तस्य संकेत काल जिज्ञासाम अनुमितवती ज्ञातवती। एवं ईशन नेत्रेण संकेत कालः अयम जिज्ञासते इति अर्थः विटनिष्ठ संकेत काल जिज्ञासा रूपः जः अर्थः सोर्थः कटाक्ष मात्रेण नेत्र संकोच मात्रेण सूक्ष्मया एव बुद्ध्या तीक्ष्णया एव बुद्ध्या ज्ञातुं शक्यते। अतः संकेत काल जिज्ञासा रूपः यह अत्र पदार्थः स इंगितात् नेत्रचेष्टया लक्षितः अस्ति। नायिकया यः सूक्ष्मः तीक्ष्णमति वेद्यत्वात् सोऽर्थः संकेत काल ज्ञातः जः संकेत कालः अर्थः स संकेत कालः अर्थः नायिकया लीला पद्मस्य निमीलनेन आच्छादनेन संकोचनेन ज्ञाप्यते। अर्थात कमलं सायंकाले निमीलति संकुचितं भवति तर्हि नायिकया स्वहस्तस्थितस्य क्रीडा पद्मस्य निमीलन रूपेण धर्मेण संकोचन रूपेण धर्मेण तम संकेत कालम ज्ञापितवती सा नायिका प्रकाशितवती। एवं अत्र नेत्रचेष्टा रूपेण इंगितेन लक्षितस्य ज्ञातस्य संकेत काल जिज्ञासा रूपस्य अर्थस्य प्रकाशनम लीला पद्मस्य निमीलन रूपेण धर्मेण अस्ति। अतः अत्र अपि सूक्ष्मालंकारः वर्तते। अत्र जिज्ञासितः संकेतकालः कयाचित् नायिकया इंगित मात्रेण विदितः चेष्टा मात्रेण विदितः ज्ञातः एवं च निशा समय संसिना निशायाः यः समयः वर्तते तम निशा समयं संसिना सूचकेन कमल निमीलनेन लीलया प्रतिपादितः चेष्टया एव प्रतिपादितः बोधितः। निशायां ही कमलस्य संकोचः भवति एवं सायंकाले जाते निशायां जातायां त्वया आगन्तव्यम् इत्यर्थः सूचितः। एवं सूक्ष्मालंकारस्य लक्षणम् इदं पर्यवसन्नं भवति। आकारेण अथवा चेष्टया ज्ञातस्य तीक्ष्णमति बोध्यस्य अर्थस्य केनचित्
क्रियादि रूपेण धर्मेण अन्यस्मय प्रकाशनम बोधनम यत् वर्तते तत्प्रकाशनम सूक्ष्मालंकारः उच्यते। तो कुतोपि लक्षितः सूक्ष्मोप्यर्थो न्यस्मय प्रकाश्यते धर्मेण केनचिद् यत्र तत्सूक्ष्मं परिचक्षते। एवं सूक्ष्मालंकारः काव्य प्रकाशकृता विचारितः। अग्रिमः अलंकारः अतिसंक्षिप्तः वर्तते सारः अलंकारः। उत्तरोत्तरमुत्कर्षः भवेत् सारः परावधिः। सारः अलंकारः भवति उत्कर्षः। पदार्थानाम् उत्तरोत्तरम् उत्कर्षः यत्र वर्ण्यते। पूर्वं प्रतिपादितम् आसीत् यत् पंक्ति रूपेण निबद्धाः ये पदार्थाः सन्ति तेषां पदार्थानां संसर्गः यः वर्तते यः संबंधः वर्तते स संबंधः उच्यते श्रृंखला। तत्र ससंबंधः कार्यकारण भाव रूपः यत्र भवति तत्र अन्योन्यालंकारः भवति इति पूर्वम् उक्तम्। किंतु स एव संसर्गः यदि उत्कर्षापकर्ष घटितः भवति तर्हि स एव संसर्गः श्रृंखलापदवाच्यः सारः उच्यते। इदं रसगंगाधरे उक्तम् अस्ति सा एव श्रृंखला संसर्गस्य उत्कृष्टापकृष्टत्वे सारः। एवं अत्र संसर्गः जः द्वयोः पदार्थयोः भवति स कश्चन संसर्गः उत्कृष्टः भवति कश्चन अपकृष्टः भवति। तो पूर्वम् अपकृष्टः संसर्गः ततः पुनः तदपेक्षया उत्कृष्टः संसर्गः ततोपि अपेक्षया उत्कृष्टः संसर्गः। तो उत्कर्षः कियन्तं यावत् वर्णनीयः कियान् अवधिः वर्तते तर्हि उच्यते परावधिः। परः वर्तते पर्यन्त भागः वर्तते। कविना यदि किंचित पद्यं लिख्यते अथवा गद्यं लिख्यते तो पद्यस्य यावत् समाप्तिः न भवति तावत् यदि उत्कर्षः गच्छेत् तब पर्यन्त भागे यह वर्तमानः उत्कर्षः स सारः सारः उच्यते। तो परः अवधिः यस्य स परावधिः उत्तरोत्तरम् उत्कर्षः सारः भवेत्। अतएव उच्यते वृत्तौ परः पर्यन्त भागः अवधिः यस्य धाराधिरोहितया तत्रैव उत्कर्षस्य विश्रान्तेः। पर्यन्त भागे अंतिम भागे एव पद्यस्य गद्यस्य वा अंतिम भागे एव उत्कर्षस्य विश्रान्ति भवति। अयम् उत्कर्षः धाराधिरोह न्यायेन धारा प्रवाह न्यायेन गच्छति। यथा कस्याश्चित् नद्याः धारा मूलस्रोतसः यदा निर्गच्छति यथा हिमालयात् काचित् नदी निसरति
तत्र तस्याः धारा न्यूना भवति, स्वल्पा भवति, किंतु अग्रे अग्रे यावत् गच्छति तो धारायाः उत्कर्षः भवति, प्रवाहस्य विस्तारः भवति। तथैव अत्र उत्तरोत्तरम् उत्कर्षस्य विस्तारः अत्र अलंकारे भवति। उदाहरणं दीयते, उदाहरणम् अस्ति राज्ये सारं वसुधा, वसुधायां पुरं, पुरे सौधं, सौधे तल्पं, तल्पे वरांगना नंग सर्वस्वम्। अत्र सारम् इति पदं यत् प्रयुक्तं वर्तते तस्य अर्थः अस्ति वरं, श्रेष्ठं। सारः बले स्थिरांशे च न्याय्ये क्लीबं बरे त्रिषु। सार शब्दः यदा बल रूपे अर्थे प्रयुज्यते, स्थिरांश रूपे अर्थे प्रयुज्यते, न्याय्य रूपे अर्थे प्रयुज्यते तदा तु पुल्लिंगः भवति, किंतु वरे वर रूपे अर्थे त्रिषु भवति, त्रिलिंगः अयं शब्दः। एवं सारम् इति यत् पदं वर्तते तत् वरस्य श्रेष्ठस्य वाचकम् अस्ति। राज्यं यत् वर्तते तत्र तु राज्यम् अस्ति, तो राज्ये सारं, सारभूतं श्रेष्ठं वस्तु किं वर्तते? वसुधा, पृथ्वी। यदि पृथ्वी एव नास्ति तर्हि भूमिः एव यदि नास्ति उर्वरा तर्हि किं तादृशं राज्यं? तो राज्ये सारं वसुधा, राज्यापेक्षया वसुधायाम् अत्र उत्कर्षः वर्णितः। एवं अग्रे उच्यते वसुधायां पुरम्। यदि वसुधा वर्तते, पृथ्वी वर्तते, किंतु यदि नगरं तत्र नास्ति, पुरं नास्ति, तर्हि न शोभनं। तो पृथिव्यामपि पुरं नगरं सारं वर्तते, वसुधातः अपि पुरस्य उत्कर्षः भवति। अत्र हि सर्वं पूर्णं भवति, सर्वाणि सौविध्यानि लभ्यन्ते। अतः वसुधायां पुरं। किंच पुरं यदि लब्धं किंतु गृहमेव नास्ति लब्धं तर्हि उच्यते पुरेपि सौधं। सुधा उच्यते हिंदी भाषायां चूना इति उच्यते, तो सुधया लिप्तं भवनं सौधम। तो सौधम यत् वर्तते उज्ज्वलं भव्यं भवनं तत्पुरे सारभूतम् अस्ति। एवं सौधम यदि भवनं लब्धम और यदि तत्र पर्यङ्कः नास्ति, शयनाय नास्ति किंचित् वस्तु, भूमौ शय्यते तर्हि न सम्यक्। तो सौधे वर्तते तल्पम, शयनं यत् वर्तते तत् सारम् अस्ति। एवं सर्वम् अस्ति, तल्पम् अपि वर्तते, किंतु यदि तत्र सुंदरी स्त्री नास्ति, अनुकूला नास्ति, तर्हि तल्पम् अपि व्यर्थं भवति। अतः तल्पे वरांगना नंग सर्वस्वम्। वरांगनाः श्रेष्ठांगनाः याः सन्ति, अथवा वरांगना श्रेष्ठा अंगना सुंदरी या वर्तते, तया सह अनंग सर्वस्वम्। अनंगस्य सर्वस्वम्
सर्वस्वरूपा वरांगना इति भावः वर्तते कि कामस्य सर्वस्वभूता या वर्तते अंगना सा एव तल्पे सारं वर्तते। एवं अत्र राज्यापेक्षया वसुधायाम् उत्कर्षः सारपदेन प्रतिपादितः, ततोपि वसुधापेक्षया पुरे उत्कर्षः प्रतिपादितः। पुनः पुरापेक्षया सौधे उत्कर्षः अत्र प्रतिपादितः, सौधापेक्षया तल्पे, तल्पापेक्षया च कामस्य सर्वस्वभूता अनंगस्य सर्वस्वभूता सर्वास्त्रभूता वरांगना तस्याम् उत्कर्षः अत्र विश्राम्यति। एवं परावधि जह उत्कर्षः वरांगना एव अत्र परावधि वर्तते। यतो हि यस्मिन् पद्ये यत् वर्णयितव्यं तत्र वरांगनायाः एव महत्त्वम् अत्र विवक्षितं वर्तते, बोधयितुम् इष्टं वर्तते। तो वरांगना या अस्ति सा एव अत्र उत्कर्षस्य परावधिः, परः पर्यन्त भागः अवधि अस्ति। तो वरांगना अस्ति परः अवधिः, यस्य तादृशः यत्र विद्यमानः उत्कर्षः यः स सारालंकारः वर्तते। तदेव उक्तम् उत्तरोत्तरम् उत्कर्षो भवेत् सारः परावधिः। एवं मम्मटेन अत्र सारालंकारः एवं प्रतिपादितः। एवं यत्र किंचित वाक्यम किंचित पद्यम भवति और तत्र पूर्वापेक्षया उत्तरोत्तरस्य उत्कर्षः वर्ण्यते, सोत्कर्षः यदि अन्तिमे पदार्थे पर्यवस्यति तदा तत्र सारालंकारः उच्यते। तर्हि उत्कर्षः एव परावधिः, परः वर्तते अवधि यस्य सः परावधिः, उत्तरोत्तरम् यः उत्कर्षः स एव सारालंकारः उच्यते। एतेन प्रतीयते यत् उत्कर्षः यः अस्ति तो एकस्मिन् एव पदार्थे यदि एतावदेव उच्यते राज्ये सारं वसुधा तदा तो उत्कर्षालंकारः उत्कर्षस्य अलंकारत्वं नास्ति। अतः द्वित्राणां पदार्थानां उत्तरोत्तरं प्रतिपाद्यमानः परावधि उत्कर्षः सारालंकारः वर्तते। इत्थम् अद्य सूक्ष्मालंकारः सारालंकारश्च मम्मटेन यदुक्तः तस्य निष्कर्षः प्रतिपादितः।